इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः रूपलाल शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी द्विदिवसीय AI शिखर सम्मेलनस्य सहाध्यक्षतार्थं श्वः पेरिस नगरं प्रस्थास्यति। देहल्याः मुख्यमन्त्री आतिशीवर्या विधानसभा निर्वाचने आम आदमी पार्टीति दलस्य पराजयानन्तरम् उपराज्यपालस्य विनय कुमार सक्सेना वर्यस्य समक्षे स्वीयं त्यागपत्रं समर्पितवती। छत्तीसगढ़े बीजापुर जनपदे सुरक्षाबलैः साकं संजाते संघर्षे 31 माओवादिनः मारिताः। अमेरिका देशेन हमास देशं प्रति इजरायली बन्धकानां विमुक्तीकरण निर्देशः प्रसारितः। अपि च क्रीडा जगति कटक बारावती खेल प्रांगणे संजाते एकदिवसीय क्रिकेट श्रृंखला प्रतिस्पर्धायाम् इंग्लैंड देशेन भारतस्य समक्षे 35 धावनाङ्कानां लक्ष्यं संस्थापितम्। अथ वार्ताः विस्तरेण। स्वारभ्य पेरिस मध्ये द्विदिवसीयस्य AI मिशन समिट इत्यस्य शिखर सम्मेलनस्य आरम्भो भविष्यति, यत्र च कृत्रिमता तंत्र विकास विषये वैश्विक नेतारः, उद्योगपतयः, शोधकर्तारश्च समवेताः भविष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी फ्रांसस्य च राष्ट्रपतिना एमेन्युएल मैक्रोन इत्यनेन शिखर सम्मेलनस्य सहाध्यक्षतां विधातुं श्वः पेरिसं प्रति प्रस्थास्यति। एतस्य कार्यक्रमस्य उद्देश्यं वैश्विक AI नीतीनां साकारीकरणं, नवाचारस्य च नैतिक दायित्वेन सह सर्जनं विद्यते। देहल्याः मुख्यमन्त्री आतिशीवर्या विधानसभा निर्वाचने आम आदमी पार्टीति दलस्य घोर पराजयानन्तरम् अद्य प्रातः देहल्याः राजनिवासे उपराज्यपालस्य विनय कुमार सक्सेना वर्यस्य समक्षे स्वीयं त्यागपत्रं समर्पितवती। आतिशीवर्या स्वीय कालकाजी आसनं विजेतुं सफला सञ्जाता। अवधेयं यत् भ्रष्टाचार दूषण प्रकरणे केजरीवालेन यदा मुख्यमन्त्री पदं त्यक्तमासीत् ततः परम् आतिशीवर्या मुख्यमन्त्री पदम् अलङ्कृतवती आसीत्। एतस्मिन् अन्तरे देहल्याः उपराज्यपालः विनय कुमार सक्सेना वर्यः देहल्याः 7म विधानसभां फरवरी मासस्य 8 दिनाङ्कपर्यन्तं निरस्तीकृतवान्। अवधेयास्पदं यत् भारतीय जनता पार्टीति दलेन देहली विधानसभा निर्वाचने 26 वर्षानन्तरं 70 आसनेषु 48 आसनानि विजित्य विजयश्री प्राप्ता। सूत्रैः प्राप्तसूचनानुसारं श्रीमोदिनः विदेशयात्रानन्तरम् अग्रिम सप्ताहे भाजपा दलं सर्वकार गठनं कर्तुं शक्नोति। दिल्ली की जनता ने बदलाव के लिए वोट दिया है। प्रधानमंत्री श्रीमान नरेंद्र मोदी के नेतृत्व के साथ चलने के लिए वोट दिया है। अब जो हमारे संकल्प पत्र में है उनको पूरा करने के लिए अब काम शुरू करेंगे। प्रधानमंत्री जी ने भी कहा है कि हम सबको दिल्ली को विकसित राजधानी बनाने के लिए काम करना है। अब हमारा फोकस विकास के लिए है। दिल्ली को कैसे बेहतर बनाना, उस दिशा में काम करेंगे। संचार तंत्रैः सह संवाद प्रसंगे भाजपेति दलस्य प्रदेशाध्यक्षः वीरेन्द्र सचदेवाः अवदत् यत् भाजपेति दलेन जनहितार्थं गृहीताः सर्वे संकल्पाः पूरयिष्यन्ते। देहली च विकसित राजधानीत्वेन विकासयिष्यते। प्रधानमन्त्री श्री नरेन्द्र मोदी देहली विधानसभा निर्वाचने दलीय विजयानन्तरम् अकथयत् यत् नैर्वाचनिक परिणामेन स्पष्टतया अवगम्यते यत् देशवासिनः विश्वसन्ति यत् भारतीय जनता पार्टीति दलस्य शासनं केन्द्रेण सह राज्येऽपि भवेतिति। देहली जनतया इदं स्पष्टीकृतं यत् देहल्याः यथार्थ स्वामिनः देहलीवासिनः एव सन्ति। देहली किञ्चन नगरमात्रमेव नास्ति, अपि तु अत्र कश्चन लघु भारतं निवसति यच्च एकं भारतं श्रेष्ठ भारतम् इत्यस्याः धारणायाः अनुरूपं विद्यते। श्रीमोदिना तथ्येऽस्मिन् अपि सन्तोषो अभिव्यक्तः यत् देहल्यां समाजस्य प्रत्येकं वर्गेण अभिव्यापक संख्यया भाजपेति दलस्य पक्षे स्वीयं मतदानं कृतम्। अत्र च महिला मतदात्र्यः भाजपेति दलस्य समग्र संरक्षणं कृतवत्यः। अतः नारी शक्ति समक्षे अस्माभिरत्र स्वीकृतस्य प्रत्येकमपि संकल्पस्य
पूर्तिर्नूनं करिष्यते। भाषमाणः श्रीमोदी प्रत्यपादयत् यत् एनडीए इत्यस्य पर्यायत्वेन सुशासनं विकासश्च वर्तेते। अनेन सहैव प्रधानमन्त्रिणा प्रोक्तं यत् भ्रष्टाचारं विरुध्य उद्घोषकर्तृ आपदलं स्वयमेव भृशं भ्रष्टाचारम् अकरोत्। भाजपा दलीयोऽध्यक्षः श्री जयप्रकाश नड्डावर्यः कथितवान् यत् प्रधानमन्त्री श्री नरेन्द्र मोदी देहली वास्तव्यानां जनानां हृदयेषु विराजते, तस्मादेव भ्रष्टाचरणे लीनम् आपेति दलं जनाः अत्र सर्वथा निरस्तीकृतवन्तः। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। छत्तीसगढ़े सुरक्षाबलैः सह संजाते संघर्षे 31 माओवादिनः सैन्यबलैः मारिताः। भुशुण्डी गोलकादि प्रहारेषु 2 सुरक्षाकर्मिणौ वीरगतिं प्राप्तौ, अन्यौ 2 च व्रणितौ अपि संजातौ इति सूचना वर्तते। गृहमन्त्री अमित शाह वीरसैन्य पारिवारिक जनान् प्रति संवेदनाः प्रकटितवान्। तेन भणितं यत् सुरक्षाबलैः बीजापुर छत्तीसगढ़े च स्वलक्ष्यं सेनया प्राप्तं। माओवादीनां मृत्योः स्थलात् बृहन्मात्रिक आयुध सामग्री अपि अधिगता अस्ति। प्रधानमन्त्री श्री नरेन्द्र मोदी देहली जनान् आश्वासितवान् यत् देहल्याम् आप सर्वकारस्य विषये नियन्त्रक महालेखा परीक्षक समाख्या प्रथम विधानसभा सत्रे प्रकाशयिष्यते। अवधेयं यत् सीएजी इति समाख्यायां देहली सर्वकारस्य कराधान नीतौ अनियमितता कारणात् 26,200 कोटि रूप्यकाणां महत्वपूर्ण राजस्वस्य क्षतिः कृता वर्तते। समाख्या विषयकं स्पष्टीकरणं विधानसभा सत्रे प्रदास्यते। आप सर्वकारेण कराधान निर्धारणे पारदर्शिता न परिपालिता, अपि च नियमानां सर्वथा उल्लंघनमपि कृतम्। इन आपदा वालों ने अपने हर घोटाले को छिपाने के लिए रोज नई नई साजिशें रची, लेकिन अब दिल्ली का जनादेश आ चुका है। मैं गारंटी दे रहा हूं, पहले विधानसभा सत्र में ही सीएजी की रिपोर्ट सदन में रखी जाएगी। भ्रष्टाचार के हर तार की जांच होगी और जिसने भी लूटा है उसको लौटाना पड़ेगा। काशी तमिल संगमम इत्यस्य सम्मेलनस्य तृतीयस्य संस्करणस्य आरम्भः अस्य मासस्य 15 दिनाङ्कात् भविष्यति। ऐषमः वर्षस्य विषयः ऋषि अगस्त्यारः इति भविष्यति। प्रतिभागिनः एतस्य कार्यक्रमस्य माध्यमेन महाकुम्भस्य अयोध्यास्थित राममन्दिरस्य चापि दर्शनानुभवं प्राप्स्यन्ति। अद्य चेन्नई मध्ये नैके विद्यालयीयाः छात्राः अगस्त्यार वर्यस्य वेशभूषां धृत्वा भ्रमणमपि कृतवन्तः। नवदेहलीस्थे भारतमण्डपे जायमानस्य विश्व पुस्तक मिलापकस्य 52तम संस्करणस्य अद्य समाप्तिर्भविष्यति। एतस्य मिलापकस्य आयोजनं राष्ट्रिय पुस्तकन्यास भारत वाणिज्य संवर्धन संघटनाभ्यां कृतम् आसीत्। अत्र प्रायः 200 प्रकाशकाः 100 वक्तारश्चापि समागताः। प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना आरब्धस्य संवादात्मक कार्यक्रमस्य परीक्षा पे चर्चा इत्यस्य 8मं संस्करणं श्वः ह्य नवदेहल्याः भारतमण्डपे आयोजिष्यते। सर्वेभ्यः प्रदेशेभ्यः चिताः 37 छात्राः प्रधानमन्त्रिणा सह साक्षात् संवादमपि करिष्यन्ति। अस्मिन् कार्यक्रमे सप्तानि ज्ञानवर्धक सत्राणि प्रचलिष्यन्ति। अमेरिका देशस्य मन्त्रिणा मार्को रूबियो वर्येण हमास देशं प्रति निर्देशः प्रकाशितः यत् तत्रत्य इजरायली बन्धकान् तत्काल प्रभावेण विमुक्तान् कुर्यात्। हमास पक्षतः 99,400 दिवसेभ्यः 3 अमेरिका जनाः बन्धकत्वेन अधिकृताः। ततः परमेव अमेरिकायाः एतादृशं वक्तव्यं श्रुतिपथं समागतम्। सूचना प्रसारण रेलवे मंत्रिणा अश्विनी वैष्णव अद्य गोरखपुर रेल स्थानकं निरीक्षितवान्। तत्रासौ गोरखपुर रेल स्थानकस्य प्रस्तावित प्रारूपस्य अवलोकनमपि कृतवान्। रेलाधिकारिभिः सह वैष्णवः विस्तृत सूचनामपि प्राप्तवान्। प्रयागराजे प्रचल्यमाने महाकुंभ मेलापके जल जीवन मिशन इत्यस्य काचित्
दर्शक दीर्घापि तत्र संस्थापिता इति वार्ताः।